श्रीगणेशाय नमः। अथ श्री व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम्। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं। ब्रह्मणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे। प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं। योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं। संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं। कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं। नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां। कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहान मादित्यं परमेष्ठिनम्। उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने। त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे। सम्भवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे। प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं। योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं। संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं। कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं। नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां। कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहान मादित्यं परमेष्ठिनम्। उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने। त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे। सम्भवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे। प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं। योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं। संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं। कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं। नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां। कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहान मादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां। कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहान मादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां। कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहान मादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे संभवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनासनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरुवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे सम्भवे स्थाणवे नित्यं शिवाय परमेष्टिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोग मीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायाशमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्मणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिं मूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसां कालाग्निं कालदहनं कामदं कामनासनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानमादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः।